अथ द्वितीयः सर्गः। तम् तु शोकपरिद्यूनम् रामम् दशरथात्मजम् उवाच वचनम् श्रीमान् सुग्रीवः शोकनाशनम्। किम् त्वया तप्यते वीर यथान्यः प्राकृतस्तथा मैवम् भूस्त्यज सन्तापम् कृतघ्न इव सौहृदम्। सन्तापस्य च ते स्थानम् न हि पश्यामि राघव प्रवृत्तामुपलब्धायाम् ज्ञाते च निलये रिपोः। मतिमान् शास्त्रवित्प्राज्ञः पण्डितश्चासि राघव त्यजे माम् प्राकृताम् बुद्धिम् कृतात्मेवार्थदूषिणीम्। समुद्रम् लङ्घयित्वा तु महानक्रसमाकुलम् लङ्कामारोहयिष्यामो हनिष्यामश्च ते रिपुम्। निरुत्साहस्य दीनस्य शोकपर्याकुलात्मना सर्वार्था व्यवसीदन्ति व्यसनम् चाधिगच्छति। इमे शूराः समर्थाश्च सर्वतो हरियूथपाः त्वत्प्रियार्थम् कृतोत्साहाः प्रवेष्टुमपि पावकम्। एषाम् हर्षेण जानामि तर्कश्चापि दृढो मम। विक्रमेण समानेष्ये सीताम् हत्वा यथा रिपुम् रावणम् पापकर्माणम् तथा त्वम् कर्तुमर्हसि। सेतुरत्र यथा बध्येत् यथा पश्येम ताम् पुरीम् तस्य राक्षसराजस्य तथा त्वम् कुरु राघव। दृष्ट्वा ताम् हि पुरीम् लङ्काम् त्रिकूटशिखरे स्थिताम् हतम् च रावणम् युद्धे दर्शनादवधारय। अबध्वा सागरे सेतुम् घोरे च वरुणालये लङ्काम् न मर्दितुम् शक्या सेन्द्रैरपि सुरासुरैः। सेतुबन्धः समुद्रे च यावल्लङ्का समीपत सर्वम् तीर्णम् च मे सैन्यम् जितमित्युपधारय। इमे हि समरे वीरा हरयः कामरूपिणः। तदलम् विक्लवाम् बुद्धिम् राजन् सर्वार्थनाशिनीम्। पुरुषस्य हि लोकेऽस्मिन् शोकः शौर्यापकर्षणः। यत्तु कार्यम् मनुष्येण शौटीर्यमवलम्ब्यताम् तदलङ्करणायैव कर्तुर्भवति सत्वरम्। अस्मिन् काले महाप्राज्ञ सत्त्वमातिष्ठतेजसा शूराणाम् हि मनुष्याणाम् त्वद्विधानाम् महात्मनाम्। विनष्टे वा प्रनष्टे वा शोकः सर्वार्थनाशनः। तत्त्वम् बुद्धिमताम् श्रेष्ठः सर्वशास्त्रार्थकोविदः मद्विधैः सचिवैः सार्ध मरिम् जेतुम् समर्हसि। न हि पश्याम्यहम् कञ्चित् त्रिषु लोकेषु राघव गृहीतधनुषो यस्ते तिष्ठेदभिमुखो रणे। वानरेषु समासक्तम् न ते कार्यम् विपत्स्यते अचिराद्रक्षसे सीताम् तीर्त्वा सागरमक्षयम्।
तदलं शोकमालंब्य क्रोधमालंब भूपते निश्चेष्टाः क्षत्रिया मन्दाः सर्वे चण्डस्य बिभ्यति लङ्घनार्थं च घोरस्य समुद्रस्य नदीपतेः सहास्माभिर्होपेतः सूक्ष्मबुद्धिर्विचारय। लङ्घिते तत्र तैः सैन्यैर्जितमित्येव निश्चिनो सर्वं तीर्णं च मे सैन्यं जितमित्यवधार्यताम्। इमे हि हरयः शूराः समरे कामरूपिणः तानरीन् विधमिष्यन्ति शिलापादपवृष्टिभिः। कथञ्चित् परिपश्यामि लङ्घितं वरुणालयं हतमित्येव तं मन्ये युद्धे शत्रुनिवर्हण। किमुक्त्वा बहुधा चापि सर्वथा विजयी भवान् निमित्तानि च पश्यामि मनो मे सम्प्रहृष्यते। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे द्वितीयः सर्गः।